जय श्री कुल देवता। श्री सूर्य व्रत कवच का श्रद्धा पूर्वक श्रवण सूर्य देव की कृपा प्राप्ति का उत्तम उपाय माना गया है। मान्यता है कि इसके 11 पाठ करने से रोग एवं कमजोरी में राहत, मान सम्मान और यश की प्राप्ति, धन एवं कार्य क्षेत्र में उन्नति तथा जीवन में सकारात्मक ऊर्जा और आत्मबल का संचार होता है। तो आइए प्रारंभ करते हैं इस दिव्य कवच पाठ को। श्री सूर्य वरद कवचम नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं
वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः
आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः
दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः। शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं। नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं। नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं। नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं
सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे नमामि भास्करं देवं लोकानुग्रहकारकं वरदं सर्वभूतानां सूर्यं वन्दे दिवाकरम् आदित्यं लोकनेत्रं तं सहस्रकिरणोज्ज्वलं प्रणमामि जगन्नाथं वरदं भक्तवत्सलं सप्ताश्वरथमारूढं पद्महस्तं प्रभाकरं सर्वाभीष्टप्रदं देवं वन्देऽहं लोकभास्करं तमोज्ञानविनाशाय रोगशोकनिवारणे सूर्यो मे सर्वदा पातु वरदो विश्वभावनः आयुरारोग्यसम्पत्तिर्धैर्यतेजो विवृद्धये कृपां करोतु मे नित्यं सूर्यो वेदमयो विभुः ग्रहपीडाभयध्वंसी पापतापनिवारकः वरदः सर्वलोकानां पातु मां मित्ररूपधृक् धनधान्यप्रदो देवो यशो विद्याविवर्धनः मनोभीष्टप्रदः सूर्यः पातु मां करुणानिधिः भक्तानुग्रहकर्ता च सर्वमङ्गलकारकः दुःखदारिद्र्यहन्ता मे सदा पातु प्रभाकरः शरणागतवत्सल्यात् वरदत्वेन भास्करः रक्षां करोतु मे नित्यं नमस्ते लोकसाक्षिणे श्रीसूर्यवरदकवचं श्रीसूर्यार्पणमस्तु।